हाँ वक्रतुंड महाकाय सूर्य समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय जैनं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यत्यजन् आत्मानं आहुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः महोदय। हाँ अद्य कस्मै इत्यस्य बहुवचनं पश्यामः वा? गतकक्ष्यायां एतत् गतकक्ष्यायां कस्मै इति पठितवन्तः किल इति विषयं सम्यक् अवगतम् इति मन्ये। तत्र किञ्चित् प्रश्नः अस्ति वा? एकः प्रश्नः महोदय। In slide number 23 you wanted to fill up the blanks with Kannada equivalent. Can we do that or can we do that later? Filling up इत्युक्ते तत्र भवान् किञ्चित् स्लैड्स् कृतवान् वा? I don't know how to do the slides, but I have the answers I have prepared. I wanted to check with you. Okay, अस्तु वदतु महोदय वदतु। Okay. The कः प्रश्नः कः कै यावनु यारु रामः रामनु रामाः रामरु केन कहि ಯಾವುದರಿಂದ ಉಪಕರಣ ರಾಮೇಣ ರಾಮನಿಂದ ರಾಮಹಿ ರಾಮರುಗಳಿಂದ ಕಸ್ಮೈ ಯಾರಿಗೆ ರಾಮಾಯ ರಾಮನಿಗೋಸ್ಕರ ಕಸ್ಯ ಯಾರ ರಾಮಸ್ಯ ಯಾರು ರಾಮನ ರಾಮಾಣಂ ರಾಮರ ಕುತ್ರ ಎಲ್ಲಿ ಸ್ಥಳಂ ಜಾಗ ರಾಮೇ ರಾಮನಲ್ಲಿ ರಾಮೇಶು ರಾಮರುಗಳಲ್ಲಿ. Is that correct? Yes, आम महोदय. Okay, thanks. अन्यत् किञ्चित् प्रश्नः अस्ति वा? आम महोदय. One word like भिक्षुकी. So for
Bhikshuki, the last homework was Bhikshukai would be right. भिक्षुकी तत्र भिक्षुकी ईकारान्त स्त्रीलिङ्गं किल Yes. ईकारान्त स्त्रीलिङ्गे कथं करणीयम् इति अहम् एकं ट्रिक् Bhikshuk. उक्तवती Kai. भिक्षुक्यै Kai. भिक्षुक्यै भिक्षुकी cut that e then भिक्षुक्यै add यै Okay. Understood. Yeah. अस्तु इदानीम् अग्रिमं पश्यामः वा आं महोदय बालकः बालकाय रामः रामाय भिक्षुकः भिक्षुकाय इति पुल्लिङ्गे एवमेव चमसः चमसाः कस्मै Masai. आसन्दः आसन्दाय कूर्चः कूर्चाय शिक्षकः शिक्षकाय छात्रः छात्राय अर्चकः अर्चकः अर्चकाय अर्चकाय अस्तु इदानीं पुल्लिङ्गे एवं भवति स्त्रीलिङ्गे बालिका बालिकायै महिला महिलायै छात्रा छात्रायै छात्रायै पाचिका पाचिकायै जवनिका जवनिकायै देवी देव्यै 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 लेखनी लेखन्यै लेखन्यै अस्तु यन्त्रं यन्त्राय कन्दुकं कन्दुकाय अस्तु इदानीं सम्यक् अवगतम् इति मन्ये अग्रिमं पश्यामः इदानीं बहुवचने सर्वे म्यूट् कुर्वन्तु म्यूट् कृतवन्तः वा इदानीमपि किञ्चित् शब्दः श्रूयते अस्तु कथम् इदानीमपि किञ्चित् शब्दः श्रूयते सुन्दरी महोदये भवत्याः म्यूट् करणीयम् इदानीं सम्यक् अस्ति अरे गायत्री महोदय अपि अस्तु इदानीं एतद् भवत् किल जननी तत्र बहवः बालकाः सन्ति जननी बालकेभ्यः दुग्धम् आनयति बालकाय इति एकवचने बालकेभ्यः इति बहुवचने शिक्षकः छात्रेभ्यः पुस्तकानि ददाति बालकेभ्यः छात्रेभ्यः धनिकः भिक्षुकेभ्यः नाणकानि यच्छति भिक्षुकाय भिक्षुकेभ्यः एवं अन्य शब्दानपि वक्तुं शक्यते वा प्रयत्नं कुर्मः वा बालकः बालकेभ्यः बालकाय बालकेभ्यः छात्राय छात्रेभ्यः भिक्षुकाय
भिक्षुकेभ्यः केभ्यः हा अर्चकः अर्चकेभ्यः एकवचनमपि वक्तव्यम् एतत्तु कर्ता अस्ति किल बालकः अर्चकः इति कर्ता अस्ति तथा नास्ति देवः हा देवाय देवेभ्यः आय रामेभ्यः बिडालकाय बिडालकेभ्यः बिडालः बिडालः बिडालाय बिडालका बिडालहाय बिडालकेभ्यः न बिडालः इति कर्तृपदमस्ति बिडालाय बिडालाय अहं दुग्धं ददामि बिडालाय एकवचने बहुवचने बिडालेभ्यः अवगतम् नृपः नृपः नृपाय नृपेभ्यः मार्गाय मार्गाय मार्गेभ्यः शिक्षकः शिक्षकेभ्यः तत्र एकवचनं वक्तव्यं शिक्षकाय शिक्षकेभ्यः शिक्षकाय शिक्षकेभ्यः इदानीम् अवगतं मन्ये अग्रिमं पश्यामः क्रमेण गच्छामः कः अस्ति गणेश महोदय वा नृपः नृपः पीडितां जलं ददातु जलम् आनयति धनं यच्छति नृपः पंडिताः सन्ति तत्र बहुवचनं sorry my mistake पंडितः धनं यच्छति अत्र बहुवचनं किल पंडितः इति एकवचनं पंडिताः इति बहुवचनमस्ति पंडिताय न पंडिताय अत्र बहुवचनं पंडितेभ्यः पंडितेभ्यः पंडितः पंडिताय पंडितेभ्यः पंडितेभ्यः धनं यच्छति धनं यच्छति इति वक्तुं शक्यते उपहारं ददाति एतदपि उपहारं अग्रिमः गायत्री महोदय अग्रिम ग्राहकः भिक्षुकाय धनं यच्छति ग्राहकः भिक्षुकेभ्यः धनं यच्छति एकनिमिषं महोदय ग्राहकः इत्युक्ते किं ग्राहकः who is a grahaka one who is in the house grahakah is the customer no so customer sorry I was grahakah I was okay grahakah आपणिकाय आपणिकाय इति एकवचनम् अत्र आपणिकाः इत्यस्ति किल बहुवचनम् I was trying to tell both अस्तु अस्तु वदतु ग्राहकः आपणिकाय धनं यच्छति ग्राहकः आपणिकेभ्यः धनं यच्छति अग्रिमः हरप्रसाद महोदय हरप्रसाद महोदय अस्ति वा न श्रूयते महोदय Okay, now? Yeah. इदानीं श्रूयते
I'll tell both forms. Hmm. Okay. वदतु No. महोदय. Aham वृद्धाय जलम आनयामि. Aham वृद्धेभ्यः जलम आनयामि. सम्यक्. हर्ष महोदय. भवती भिक्षुकाय अन्नं ददातु. भवती भिक्षुकेभ्यः अन्नं ददातु. कल्पना. बालिका जनकाय औषधं यच्छति. बालिका जनकाभ्य औषधं यच्छति. जनकेभ्य बालिका जनकेभ्य औषधं यच्छति. विसर्गं सम्यक् वक्तव्यं महोदय. जनकायः न जनकेभ्यः. जनकेभ्यः. इदानीं सम्यक् अस्ति. अस्तु. मुरलीधरन् महोदय. अहमस्मि महोदय. कार्तिक् महोदय अस्ति वा? वदतु महोदय. वैद्यः रुग्णाय औषधं यच्छति. वैद्यः रुग्णेभ्यः औषधं यच्छति. मुरलीधरन् महोदय. जनकाय उपहारं ददाति. उपः जनकेभ्यः उपहारं ददाति. प्रिया प्रीति महोदय. नृपः पंडिताय धनं उपहारं ददाति. नृपः पंडितेभ्यः उपहारं ददाति. कोऽपि उपनेत्राणि न दीयन्ते वा? निर्मल मैम. निर्मल महोदय अस्ति वा? वदतु महोदय. Upanetram, I want to see where I can use. Balika vridhebhyah upanetrani dadati. एकवचने. बालिका वृद्धाय उपनेत्राणि ददाति. वृद्धाय सम्यक् वक्तव्यं. वृद्धाय इति वदति चेत् तथा किं भवति? तत्र यकारस्य सम्पूर्णतया उच्चारणं स्पष्टतया न भवति. अतः वृद्धाय इति. इदानीं स्त्रीलिङ्गे पश्यामः. जनकः बालिकाभ्यः. स्त्रीलिङ्गे एकवचने किम् आसीत्? कोऽपि वक्तुं शक्यते वा? बालिकाय. बालिकाय. बालकाय पुल्लिङ्गे. स्त्रीलिङ्गे बालिकया. बालिकायै. बालिकायै आसीत्. बालिकायै. तस्य बहुवचनं किं भवति? बालिकाभ्यः. जनकः बालिकाभ्यः सङ्गणकं क्रीणाति. सखी महिलाभ्यः छत्राणि यच्छति. बालकः जननीभ्यः. अत्र किञ्चित् कट् न कर्तव्यम्. एकवचने वयं किं कुर्मः? जनन्यै इति. किन्तु बहुवचने सम्पूर्णतया वक्तव्यं. जननीभ्यः, लेखनीभ्यः. एवम्. अवगतम्? अस्तु. इदानीं प्रिया महोदय भवती वदतु.
भवान् भवान् अग्रजायै उपहारं ददाति। भवान् अग्रजाभ्यै उपहारं ददाति। रमेश महोदय। वैद्यः रुग्णाभ्यः औषधं यच्छति। वैद्यः रुग्णायै औषधं यच्छति। हाँ सुंदरी रीटा महोदय। Mate, just 1 second. I have to try Janani, na? Janani. Janani. Putraya. Putraya. Putraya is a plural. एकवचने वदतु। पुत्रै पुत्र्यै प्रसादं ददाति। जननी पुत्रीभ्यः प्रसादं ददाति। सम्यक् सम्यक्। हाँ सुंदरी महोदय। वैद्यः रुग्णायै औषधं यच्छति। वैद्यः हर्ष महोदय म्यूट करोतु कृपया। वैद्यः रुग्णाभ्यः औषधं यच्छति। हाँ योगेश महोदय। हाँ सम्यक् अस्ति। हाँ सम्यक् अस्ति। हाँ योगेश महोदय। I think Vayam nobody did. Vayam Malayai Pushpani Krinatu. Vayam Krinatu iti nama. Vayam de प्रथमं तत्र अत्र पश्यतु महोदय। अत्र वयं आनयाम नैवेद्यम् एवं तदनन्तरम् अत्र किञ्चिदपि स्वीकर्तुं शक्यते। वयं देव्यै नैवेद्यम् आनयामः। देवीभ्यः नैवेद्यम् आनयामः। सम्यक् सम्यक् अस्तु। इदानीम् अग्रिमं पश्यामः वा। नपुंसकलिङ्गे यन्त्रम् अस्ति। अहं यन्त्रेभ्यः अहं यन्त्राय तैलम् आनयामि। अहं यन्त्रेभ्यः तैलम् आनयामि। सः क्रीडाङ्गणाय तृणं क्रीणाति। सः क्रीडाङ्गणेभ्यः तृणं क्रीणाति। भक्ताः मन्दिराय दानं ददति। भक्ताः मन्दिरेभ्यः दानं ददति। अत्र ददति इति किमर्थमस्ति कोऽपि वक्तुं शक्यते वा? गिव्स। तत्तु ददाति। भक्ताः अस्ति तदर्थं बहुवचने ददति। भक्ताः इति बहुवचनं। एकवचने ददाति इति भवति। अत्र बहुवचनमस्ति अतः ददति इति रूपम्। अस्तु। इदानीं गायत्री महोदय। सा पुस्तकानि I'll just
किल अन्वेषणं करोति नो परीक्षायां कुर्वन्ति सा आहनानि सा पुस्तकानेभ्यः परीक्षायां कुर्वन्ति no कुर्वन्ति इलकम् सर्वत्र अभ्यासनम् अन्वेषणं सा सर्वत्र अन्वेषणं करोति तद् सम्यक् अस्ति सर्वत्र अन्वेषणं करोति मध्ये किञ्चित् योजनीयं तत् किं भवितुं शक्यते सा वाहनेभ्यः न वाहनाय इति एकवचनं वाहनेभ्यः सर्वत्र अन्वेषणं करोति अस्तु गणेश महोदय सैनिकः युद्धेभ्यः प्रशिक्षणं कुर्वन्ति एकवचने सैनिकः युद्धाय प्रशिक्षणं कुर्वन्ति सैनिकः इति वदति चेत् प्रशिक्षणं करोति सारी अस्तु हरप्रसाद महोदय हरप्रसाद महोदय अस्ति वा भीमः एकवचन भीमः सौगन्धिका पुष्पाय सर्वत्र अन्वेषणं करोति तत् अत्र सर्वत्र अन्वेषणं करोति ओके सर्वत्र अन्वेषणं करोति करेक्ट भीमः सौगन्धिका पुष्पाय सर्वत्र अन्वेषणं करोति भीमः सौगन्धिका पुष्याभ्यः पुष्प शब्दमस्ति पुष्पेभ्यः सौगन्धिका पुष्पेभ्यः सर्वत्र अन्वेषणं करोति अग्रिमः हर्ष महोदय सः सः मित्राय ग्रन्थालयं गच्छति सः मित्रेभ्यः ग्रन्थालयं गच्छति सम्यक् अस्ति वा कोऽपि वक्तुं शक्यते वा मित्राभ्यः न मित्राभ्यः नास्ति मित्रेभ्यः एव sentence is not correct I think sorry पुस्तकानि सः मित्राय कीलफलकानि आनयति सः
मित्रेभ्यः कीलफलकानि आनयति. अग्रिमम्. Mahodaya, what is the meaning of Kilafalakani? कीलफलकम् इत्युक्ते what do you call that? Nails. कीलम् इत्युक्ते nails. Board with nails, something like that. It can be, it suits soldiers actually. Okay. Shield. They use shield, no? Okay. कार्तिक महोदय किञ्चित् वक्तुम् इच्छति. महोदय, भवान् मित्राय मधुराणि यच्छतु. भवान् मित्रेभ्यः मधुराणि यच्छतु. सैनिकाः युद्धाय कीलफलकानि आनयति. सैनिकाः युद्धे कीलफलकानि आनयति. कीलफलकानि आनयन्ति इति तत्र टङ्कणदोषमपि अस्ति. आनयन्ति इति वक्तव्यं किल. सैनिकाः इति बहुवचनमस्ति. अतः अत्र प्रशिक्षणं कुर्वन्ति इति भविष्यति. प्रशिक्षणं कुर्वन्ति. अस्तु. अग्रिमः कल्पना महोदय वा? अहं मित्राय शीलातैलम् आनयामि. अहं मित्रेभ्यः शीलातैलम् आनयामि. शीलातैलम् इत्युक्ते किम्? It's oil, cool oil, to cool tailam. No. Sheila. No. Shila. It is not Sheila. It is Shila. Shila. Shila tailam. संगणक यंत्राणि. एकनिमिषम्. शिला तैलम् इत्युक्ते किम्? शीला तैलम् is oil. तैलम् is oil. सर्वे जानन्ति. शिला तैलम् इत्युक्ते किम्? पुष्पाणि. Machine oil. वाहनाय शिलातैलम् वाहनाय. सः वाहनाय शिलातैलं. सः इति अहं वाहनाय शीलातैलम् आनयामि. अहं वाहनेभ्यः शीलातैलम् आनयामि. तत्र शीला इति न वक्तव्यं महोदय. शिलातैलं. Mahodaya, what is the meaning of Shilataila? This petrol. Lubricant. Rock oil. Translated very crudely. Yes. Rock oil. Yeah. Petrol, as in petroleum, is also referred to as crude oil. Is referred to. Yes. Yeah, it is really petrol. अस्तु. केभ्यः यन्त्राय. अत्र कस्मै इति एकवचने, बहुवचने केभ्यः. इदानीं कार्तिक महोदय. आम् महोदय. जलं वृक्षेभ्यः आवश्यकम्. मुरलीधरन् महोदय. Grandfather, Pitamaha.
Ashirvadah, use dada. Grandchildren? Children, I'm not getting what exact word. Pautrebhyah. Pitamahaha. Pautrebhyah. Ashirvadam. Dadati. Dadati. If it is ekavachanam, Pautraya. Pautraya. Nirmal Mahodaya. Grishma Kale. Khage Jalam. For keeping what it is, ma'am? Thapayatu. Thapyatu. Grishma Kale. Yeah. विहगेभ्यः खगेभ्यः इत्यपि वक्तुं शक्यते विहगेभ्यः इत्यपि एकवचने कृपया ग्रीष्मकाले विहगाय जलं स्थापयतु विहगाय जलं स्थापयतु प्रीति महोदय daughters पुत्र्यः जनकेभ्यः रोटिकां पचति पचन्ति एकवचने पुत्र्यः जनकाय रोटिकां पचन्ति अत्र एतदपि डाटर्स् अपि डाटर् एकमेव डाटर् अस्ति तदा पुत्री जनकाय रोटिकां पचति बहवः पिताः सन्ति एका तदा पुत्री जनकेभ्यः रोटिकां पचति अस्तु प्रिया महोदय अहं जवनिकेभ्यः वस्त्रं क्रीणामि अहं जवनिकाभ्यः वस्त्रं क्रीणामि अहं जवनिकाभ्यः वस्त्रं क्रीणामि एकमेव जवनिका अस्ति तदा अहं जवनिकाय वस्त्रं क्रीणामि जवनिकाय वा जवनिकायै अहं जवनिकायै वस्त्रं क्रीणामि रमेश महोदय जननी पुत्रेभ्यः शाटिकां ददाति शाटिकाम् अत्र बहवः शाटिकेभ्यः नास्ति you said putribhyah she is giving to whom to her daughters how many she is giving then पुत्रीभ्यः शाटिकाः यच्छति शाटिकां यच्छति is एकवचने किल बहुवचने शाटिकाः यच्छति रीटा महोदय महोदय he brings sweets for his sisters सः आनयति मधुराणि भगिनेभ्यः
सः भगिनेभ्यः भगिनेभ्यः वा भगिनीभ्यः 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 मधुराणि आनयति। एका एव भगिनी अस्ति, तदा किं करोति? भगिनीयै भगिन्यै भगिन्यै न is half भगिन्यै। Yes. धन्यवाद महोदय। हाँ, सुंदरी महोदय। grandmother ma I'm not getting grandmother. मातामही, पितामही. Okay, and granddaughter, Dauhitri, Matamahi, Dauhidribhyah Motakani Dadati. पश्यामः वा? अत्र पितामही इति स्वीकृतं। पितामही पौत्रीभ्यः मोदकानि यच्छति। Dadati also you can say. आम् आम् आम्। योगेश महोदय। वयं वृक्षेभ्यः जलं ददातु। न, वयम् इति न, यु इति अस्ति किल। वयम् इत्युक्ते अहम् एव। त्वं वृक्षेभ्यः जलं ददातु। भवान् भवति। इदानीं त्वम् इति न पठितं किल। भवान् अथवा भवति इति उपयोक्तव्यम्। गायत्री महोदय। गायत्री महोदय अस्ति वा? अस्ति अस्ति महोदय। सः मित्रेभ्यः forgives. What do you say forgives? No, मतलब मित्रेभ्यः उपायनम् उपायनम् उपायनं ददाति। गिफ्ट्स् इति बहुवचनम्। आनयति। सः मित्रेभ्यः उपायानानि आनयति। गणेश महोदय। गणेश महोदय अस्ति वा? अस्तु, हरप्रसाद महोदय। Yeah, I will go. The patient goes to the hospital for medicines. Rugnaha, or it may be Rugna. Rugnaha medicines, Aushadaya. Aushadalayam
गच्छति. रुग्ण औषधेभ्यः चिकित्सालयं गच्छति. हर्षा महोदय. ओके. वयं मन्दिरेभ्यः दानं ददामः. ददामः वा? यच्छामः. दद्मः. दद्मः. अस्तु. इदानीं चेत् नो चेत् इति अस्ति. बुभुक्षा अस्ति चेत् भोजनं करोतु. If you are hungry, भोजनं करोतु. ग्रीष्मकालः अस्ति चेत् व्यजनं चालयामि. सायंकालः भवति चेत् बालकाः क्रीडन्ति. नो चेत् शीघ्रम् आगच्छतु. नो चेत् लोकयानं निष्क्रमणं करोति. धनम् अस्ति चेत् दानं करोति. नो चेत् मास्तु. दानं करोतु इति वक्तव्यम् अत्र. गृहकार्यम् अस्ति चेत् सः पठति. नो चेत् क्रीडति. अवगतम्? सर्वे एकम् उदाहरणवाक्यं वदन्ति वा? कल्पना महोदय. चेत् नो चेत्. कल्पना महोदय नास्ति वा? अस्तु. कार्तिक महोदय वदति वा? time to think. ओके. अस्तु. कार्तिक महोदय वदतु. अस्तु महोदय. सः कन्दुकं दण्डम् अस्ति चेत् क्रिकेट् क्रीडां खेलति. नास्ति चेत् अन्य कोऽपि क्रीडां खेलति. नो चेत्. नास्ति चेत् इति मास्तु. नो चेत्. नो चेत्. नो चेत्. मुरलीधरन् महोदय. कार्यं समाप्तं चेत् भवान् गच्छतु. कार्यं न समाप्तं चेत् भवान् न गच्छतु. करेक्ट ओन्ली. तत्र समाप्तं चेत् भवान् गच्छतु. नो चेत् तत् वक्तव्यं. नो चेत् न गच्छतु. नो चेत्. निर्मल महोदय. वर्षा भवति, वर्षा न भवति चेत् उद्याने भ्रमामि. नो चेत् निद्रा करोमि. निद्रां करोमि. सम्यक्. प्रीति महोदय. विरामः अस्ति चेत् आगच्छतु. एकं वाक्यं. पादत्राणम् अस्ति चेत् कृपया बहिः तिष्ठतु. नो चेत् आगच्छतु. उक्तवती महोदय एकवारं. पादत्राणम् इति
इत्युक्ते चप्पल् खलु हा पादत्राणम् अस्ति चेत् कृपया बहिः तिष्ठतु नो चेत् आगच्छतु like outside the house you have to be outside the house or temple or something if you are having. No, you want to keep that padatranam outside, that person should be outside. Person if they should have be outside. Then, chappal, okay, they should then, be outside. Okay, then no problem. Astu. Means their leg will be dirty, so they have to be outside. Okay. Astu. Priya Mahoday. For exam, it is pariksha, right? Pariksham asti chet am padhami, no chet दूरदर्शनं पश्यामि. Serial pashyati va? Astu. Ramesh Mahodaya. मधुराणि क्रीणातु नो चेत् न क्रीणातु. पुनरेकवारं वदतु महोदय. धनम् अस्ति चेत् मधुराणि क्रीणातु नो चेत् न क्रीणातु. अस्तु. रीटा महोदय. धन्यवादः. Yes. I was to say if mother is giving food, then I will eat it. Otherwise, I will go to the school. So I tried Janani Bhojanam Pariveshayati Chet Aham Bhojanam Karomi. Janani Bhojanam Pariveshayati no Bhojanam. Tatra no chet itself is paryaptam. No need to say the entire sentence again. Okay. No chet aham vidyalayam gacchami. Punarekavaram vadatu. Janani bhojanam pariveshayati chet aham bhojanam karomi. No chet aham vidyalayam gacchami. Samyak. Sundari Mahodaye. Aham lekani asti chet गृहकार्यं लिखामि नो चेत् अहं दूरदर्शनं पश्यामि. भवती अपि सीरियल् पश्यति वा? अस्तु अस्तु. महाभारतं सीरियल्. महाभारतं पश्यति वा? अस्तु अस्तु. महाभारतं पश्यामि. योगेश महोदय. हिमवर्षा अस्ति चेत् गृहं क्रीडति नो चेत् क्रीडाङ्गणे क्रीडति. कः क्रीडति? क्रीडाङ्गणे. कः? Who plays? बालकः. That you didn't say, no? You must add that. So I repeat. हिमवर्षा अस्ति चेत् बालकः गृहं क्रीडति नो चेत् बालकः क्रीडाङ्गणे क्रीडति. गृहं क्रीडति इति न, गृहे क्रीडति. गृहे क्रीडति. धन्यवादः. गायत्री महोदय. आगच्छति चेत् अहं गच्छति न चेत् अहं पादेभ्यः गच्छामि. पुनरेकवारं वदतु महोदय. आगच्छति चेत् अहं गच्छामि न चेत् अहं पादेभ्यः गच्छामि. पादेभ्याम् इति नास्ति, पादाभ्यां गच्छामि. गणेश महोदय.
Ganesh Mahodaya nasti va? I think I some don't believe. here He some has some internet audio problem. some I will try problem. now. Kalpana. Ekanimisam. No, no. Haraprasad Mahodaya. Prasad, yeah. Pratah kale coffee asti chet aham agacchami no chet mastu. No chet na agacchami. Na agacchami. Okay. Harsha Mahodaya. वर्षा अस्ति चेत् छत्राणि आवश्यकं नो चेत् मास्तु. No chet छत्राणि न आवश्यकानि. अस्तु कल्पना महोदये इदानीं वदतु. कल्पना महोदये अस्ति वा? अस्तु. वस्त्रम् आवश्यकं चेत् क्रीणोतु नो चेत् मास्तु. क्रीणोतु इति वा? क्रीणतु क्रीणातु. अस्तु इदानीं अद्य किञ्चित् लघुनाटिका अस्ति वा न वा? अद्य नास्ति महोदय. अस्तु किमपि समयः न आसीत्. लभ्यते प्राक्टिस् न कृतवन्तः. कोऽपि न आगतवन्तः. कोऽपि न आगतवन्तः वा? किमर्थं? कार्तिक महोदय गणेश महोदय हर्षा महोदय आसन्. हर्षा महोदय नासीत् तत्र. हर्षा महोदय अपि महोदय अस्ति परन्तु अत्र प्राक्टिस् न कृतवन्तः. अग्रिम कक्षायां सर्वेषां उत्साहवर्धनाय किञ्चित् करणीयं किल? महोदय कथां श्रावयामः वा? किमपि डिफरेंट I mean भिन्न रीत्या कथां श्रावयितुं शक्यते किन्तु तत्र टेक्स्ट् आवश्यकम्. अस्तु सुलभ पञ्चतन्त्रातः तथा एव अथवा कोऽपि कथां वयं लेखितुं शक्यते. लेखितुम् अथवा पठितुम् अपि शक्नुमः वा? आम्. अस्तु अन्य एक another thought भवती यदि डिक्टेशन् दीयते चेत् डिक्टेशन् I mean पदानि अत्र वयं लिखितुं वाट्साप् अथवा गूगल ड्रैव्स् मध्ये प्रेषयामः. करेक्शन् कर्तुं पुनः प्रेषयति वा? कर्तुं शक्यते. तथा कुर्मः. It will be a good practice. आम्. इदानीं कर्तुम् इच्छन्ति वा? That's a thought I'm just putting out. Everybody can contribute. अस्तु महोदय. Like all these jananibhyah, janakebhyah, I mean these problems will get resolved if you do that.
sort of अस्तु कार्तिक महोदय एकवारं तृतीया विभक्ति अस्ति किल तत् तदनन्तरं षष्ठी विभक्ति तद्विषये किञ्चित् क्लेशः अस्ति केचनानां कृते तदेकवारं भवान् वक्तुम् इच्छति वा कथं सम्यक् अस्तु तृतीया विभक्ति के विभक्ति इति वयम् इदानीं न पाठितवन्तः किल अस्तु अस्तु पुनरावर्तनं कक्षां वदामि वा अथवा इदमेव वदिष्यामि अत्र एकवारं वदतु अत्र एकवारम् अस्तु षष्ठी विभक्ति प्रथमतः वदिष्यामि तदनन्तरं तृतीया विभक्ति वदिष्यामि षष्ठी विभक्ति is about whose इति पदम् अस्ति चेत् आङ्ग्लभाषायां तत् कस्य भविष्यति चेत् उपयुज्यम् mine that is mama अथवा आचार्य महोदयास this book belongs to me, this book is mine इति मम पुस्तकम् तत्र षष्ठी विभक्ति भविष्यति whenever we want to say something is mine or something belongs to somebody, it is only a belonging that comes to it, then it is षष्ठी विभक्ति. यदि with that something it's an instrument to do an activity, then it is tritiya vibhakti. For instance, danda idam mama dandam. I can use that. Dandam is a stick, but technically let's take it as a bat. Idam mama dandam. Aham dandena kandukam tadayami. That is, with this stick I am going to hit. So now danda or the bat, it becomes an instrument to use it. So that is the difference between the usage. Now can use dandasya tadayami? No, it cannot. It can never be dandasya tadayami. It has to be only dandena tadayami. What is that instrument that is being used? सुधाखण्डः अस्ति सुधाखण्डेन लिखामि लिखामि सुधाखण्डस्य उपयोगं करोमि उपयोगं कर्तुं लिखामि कृत्वा कृत्वा we can say सुधाखण्डस्य वर्णः श्वेतः सम्यक् बहु सम्यक् महोदय oh, I forgot. I had it. So just one more point that I want to make, Mahodaya. Before that, in the sixth case, it is still describing the object. It is not being used as an instrument in any which way. When we are trying to use it as an instrument for something, we use the third. Yeah. Avagatam? Avagatam, yeah. Astu, that's all. Astu. Idanim. Mahodaya, one question. So what is the difference between Edi and Tarhi is same as
chet and not chet, right? Yadi, a little difference is there. If then, yadi tarhi. Yeah. Here, if not. If and if not. So yadi and yadi is if, and if this condition is satisfied, then I will do something. Yeah. No chet means if this condition is not satisfied. Right. Chet and yadi are perhaps the same. If. Astu. Okay. Idanim Mahodaya vadatu. Ramesh Mahodaya vadatu. Chet is avyaya padaniva. Chet avyaya padaniva. Chet avyaya padaniva. Mahodaya. Astu. Idanim agrimam pashyamah va? पुनरावर्तनं कुर्मः अद्य पर्यन्तं किं किं पठितं तत्सर्वं क्रमेण गच्छामः कः प्रारम्भं करोति कार्तिक महोदय भवानेव अस्तु महोदय सः कः सः सचिनः सचिनः किं करोति सचिनः कन्दुकं ताडयति इदं क्रमम् एव अहं न गमिष्यामि किञ्चित् सचिनः किं ताडयति सचिनः कन्दुकं ताडयति सचिनः किं कन्दुकं ताडयति सचिनः रक्तवर्णं कन्दुकं ताडयति सचिनः कति कन्दुकानि ताडयति सचिनः रक्तवर्णानि कन्दुकानि बहूनि ताडयति सचिनः कदा रक्तवर्णानि कन्दुकानि बहूनि ताडयति सचिनः दिनपर्यन्तं रक्तवर्णानि कन्दुकानि ताडयति सचिनः कुत्र रक्तवर्णानि कन्दुकानि दिनपर्यन्तं ताडयति सचिनः उद्याने रक्तवर्णानि कन्दुकानि दिनपर्यन्तं ताडयति सचिनः केषां रक्तवर्णानि कन्दुकानि दिनपर्यन्तम् उद्याने ताडयति सचिनः सर्वेषां कन्दुकानि सर्वेषां रक्तवर्णानि कन्दुकानि दिनपर्यन्तम् उद्याने ताडयति सचिनः केन रक्तवर्णानि कन्दुकानि दिनपर्यन्तम् उद्याने दिनपर्यन्तं ताडयति सचिनः दण्डेन दिनपर्यन्तं रक्तवर्णानि कन्दुकानि उद्याने ताडयति सचिनः केभ्यः रक्तवर्णानि कन्दुकानि दिनपर्यन्तम् उद्याने दण्डेन दिनपर्यन्तं ताडयति साधारण जनेभ्यः मनोरञ्जनेभ्यः सचिनः दिनपर्यन्तं
रक्तवर्णानि कन्दुकानि दिनपर्यन्तम् उद्याने ताडयति। ओ सचिनः क्रिकेट् खेलति वा? आम्, सचिनः क्रिकेट् पराङ्गत खेलति। सम्यक् सम्यक् महोदय। अत्र प्रेक्षकाणाम् इत्यपि वक्तुं शक्यते। Mahoday, Sarvesham, he used Sarvesham. What is it? Sarvesham. Kada. Kasya, Sarvesham, everybody's. Everybody's. Kasya. Kasya Kesham. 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 Okay. Yes, Bahuvachana. So everybody's bowling he hits was the concept. इदानीं करोना ताडयति महोदय, he is fighting with corona. रमेश महोदय। इदानीं करोना अस्तु, अग्रिमः मुरलीधरन् महोदय, भवान् वदतु। क्षम्यताम्, अग्रिमवर्गे अहं वदामि। एवं वा? अस्तु, निर्मल महोदय। अस्तु, निर्मल महोदय। Okay, let's start. ओके मास्तु। अस्तु, एवम्। अस्तु। भवती शिक्षिका। भवती शिक्षिका वा? आम्, भवती शिक्षिका। भवती किं पाठयति? भवती संस्कृतं पाठयति। भवती कति पाठः पाठयति? भवती बहवः पाठः पाठयति। भवती बहवः पाठः कदा पाठयति? भवती बहवः पाठः प्रातःकाले पाठयति। भवती प्रातःकाले बहवः पाठः कुत्र पाठयति? भवती प्रातःकाले बहवः पाठः अन्तर्जाले पाठयति। भवती अन्तर्जाले बहवः पाठः कस्य पाठयति? भवती अन्तर्जाले बहवः पाठः छात्रस्य पाठयति। No. That is not correct. कस्य कृते इति वक्तुं शक्यते। कस्य कृते? छात्रस्य कृते पाठयति। But then the Cain is the next one is same, right? केन पाठयति? That is also छात्रेण पाठयति। न instrument. Okay. Sorry. Okay. So भवती बहवः पाठः केन पाठयति? भवती I just skip those things. भवती प्रातःकाले अन्तर्जाले प्रातःकाले बहवः पाठः छात्रस्य कृते पुस्तकेन पाठयति। Sorry, Nirmal Mahoday, what pate? I didn't understand the word what you're using. Part is like chapter. Sorry, what?
Chapter. Oh, chapter. Okay. Pathe. Dhanyavada, Mahoday. Thank you. The last one I am not getting, man. Kasmai. तत्रापि तत्र एकं तु कस्य कृते तथा उक्तं किल अत्र कस्मै पाठयति ओके भवती कस्मै पाठयति भवती छात्रेभ्यः पाठयति अस्तु अत्र पाठाः इति वदति किल तद् पाठान् इति वक्तुं शक्यते ओके भवती किं करोति भवती पाठं पाठयति अथवा पाठान् पाठयति बहु पाठान् सम्यक् उत्तमः प्रयत्नः महोदय प्रीति महोदय प्रयत्नं करोमि सा पेटिका सा लघु पेटिका वा आम् सा लघु पेटिका विरामः पेटिका विरामः दिने किं पेटिकायां किम् अस्ति तत् प्रष्टुं लघुपेटिकायां किम् अस्ति कति लघुपेटिकाः सन्ति 5 लघुपेटिकाः सन्ति लघुपेटिकायां किम् अस्ति लघुपेटिकायाम् आभरणानि सन्ति भवती 5 लघुपेटिकाः सन्ति इति उक्तवती किल अतः पेटिकायाम् इति न बहुवचनं पेटिकासु what is the question पेटिकासु किमस्ति पेटिकासु आभरणानि सन्ति पेटिकासु कदा गायत्री महोदय म्यूट कदा उपयुज्यं करोति उपयोगं करोति पेटिकासु ट्रावेल् यदि अहं प्रयाणं करोमि तर्हि यदा अहं प्रयाणं करोमि तदा अहं उपयोगं करोमि I already asked कस्याः पेटिकाः कस्याः पेटिकाः सन्ति वा सन्ति मम पेटिकाः सन्ति आभरणानि केन आनयति आनयामि
केन आनयामि आभरणानि पेटिकेन पेटिकया पेटिका इति स्त्रीलिङ्गं किल पेटिकया आनयामि पेटिकया आनयामि कस्मै कस्यै कस्यै अथवा काभ्यः आभरणानि आभरणानि कस्यै ददामि आभरणानि कस्य ददामि आभरणानि पेटिका so petik आभरण whom to whom it won't come no आभरणानि पुत्रीभ्यः ददामि सम्यक् प्रिया महोदय आं महोदय अहं प्रयत्नं कुर्मः करोमि प्रयत्नं करोमि एतत् किम् एतत् मन्दिरम् एतत् गृहं वा न एतत् मन्दिरम् मन्दिरे किं किं गच्छति इस् दट् रैट् महोदय के गच्छन्ति मन्दिरे के गच्छन्ति मन्दिरे जनाः गच्छन्ति अर्चकाः मन्दिरे अर्चकाः मन्दिरं कति वादने what do you say for open महोदय उद्घाटयन्ति अर्चकाः कति वादने मन्दिरम् उद्घाटयन्ति अर्चकाः 5 वादने मन्दिरम् उद्घाटयति no that's kada right अग्रिमः प्रश्नः कदा जनाः कदा मन्दिरे आगच्छन्ति जनाः दिने मन्दिरे आगच्छन्ति मन्दिरं कुत्र अस्ति मन्दिरं सर्वत्र अस्ति कस्य मन्दिरम् अस्ति शिवस्य मन्दिरम् अस्ति भक्ताः केन मन्दिरम् आगच्छन्ति okay how do they come how do they come to the temple okay भक्ताः केन मन्दिरम् आगच्छन्ति भक्ताः वाहनेन मन्दिरम् आगच्छन्ति कस्मै yeah I can't कस्मै भक्ताः कस्मै दानं कुर्वन्ति भक्ताः
Bhaktaah, for poor people, निर्धनाः निर्धनेभ्यः दानं कुर्वन्ति. भक्ताः केभ्यः दानं कुर्वन्ति? भक्ताः निर्धनेभ्यः दानं कुर्वन्ति. अस्तु, इदानीं समयः अभवत्. अग्रिमकक्ष्यायां अन्ये ये कोऽपि अद्य न कृतवन्तः, एतद् रीत्या ये न उक्तवन्तः ते सर्वे अग्रिमकक्ष्यायां वदन्ति. In the next class, those who have not practiced this, they will do it in the next class in the beginning itself. Then we will go to the new lesson. एवं कुर्मः वा? एकसप्ताहम् अस्ति, सम्यक् अभ्यासं कृत्वा शीघ्रं शीघ्रं वक्तव्यं. You should not take so much time. Now all these things are repeated in each class, so you should be able to do it faster. Will you all practice and do it in the next class? Today's all these 3 exercises were very good, very good. They were means invoking all faculties of mind. How to do, and most of the time I am stuck with when I am using Striling. Striling needs practice only. With practice, you will do better. Simply listening to the class and simply doing homework from the book, that won't help. Speaking, you should practice. I have seen you people before the class commences, you people speak in English. Stop that. संस्कृत भाषायाम् एव वक्तुं प्रयत्नं कुर्वन्तु. आं महोदय. अग्रिमकक्षा प्रतिदिनं, not only on the day of the during the class hours, pratidinam sarvatra, whatever activity you do, immediately go to Sanskritam, link it to Sanskritam. Then you will learn faster. How to say will come. Somebody is will come tomorrow. Swaha. Shvaha agamishyati. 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 Shvaha kopi atithihi agamishyati va? न महोदय. आचार्य महोदय, आगामी कक्षायां अहं प्रार्थना करोमि. प्रार्थनां करोति वा? अस्तु महोदय, धन्यवादः. किं कथा श्रावयति महोदय? भवती एव वदतु. अस्तु, अहं तत्र क्रमेण गच्छामः वा? तथापि कर्तुं शक्यते. प्रथमं भवती कार्तिक महोदय कुर्वन्तु, because you are much better atah. Then the others will do. Help them, they will also do like that. कार्तिक महोदय, भवान् करोति वा अहं करोमि वा? पश्यामः पश्यामः. अस्तु अस्तु. समयः नास्ति वा महोदयस्य? What are we talking? कथा अग्रिमकक्ष्यायां किञ्चित् कथां पठामः इति इच्छा अस्ति. अतः अस्तु, अहं करोमि प्रथमम्. अस्तु अस्तु, दृश्यामः. स्टोरी फ्रॉम बुक अथवा स्वलिखितं कथाम् अहं करोमि. न, कथा इति कथा एव न, भवतः स्वानुभवः. युगादि उत्सवः आगच्छति किल, तत् कथं सर्वे तस्य आचरणं कुर्वन्ति, समग्र देशे कथं भवति, अहं वदामि महोदय.
एवं विभिन्न अनुभवमपि लेखितुं शक्यते, लिखित्वा अत्र वदन्तु. Next class onwards we will keep half an hour for your own writing. Whatever you write, you read that in the class. Own stories will do much good. Yes. That way you will learn to write well. Otherwise, reading from the book, writing from the book, from some other book, that will not help you much. आचार्य महोदय, आगामी मंगलवासरे युगादि पर्वः भविष्यति. पञ्चाङ्गश्रवणं भविष्यति. तदर्थं कक्षा अस्ति वा अथवा विरामम् अस्ति वा अथवा अस्ति चेत् अहं न आगमिष्यामि. एवं वा? आं पृच्छामि महोदय. मम कृते क्लेशः नास्ति. किमर्थम् इत्युक्ते अहं कुवैत् देशे अस्मि किल. अत्र प्रातः 4 वादने भवतः कक्षा भवति. अतः मम कृते चिन्ता नास्ति. भारतदेशे सन्ति चेत् किञ्चित् क्लेशः भविष्यति. I finish my class and then do the work and all. So, समापयामः वा? About the class holiday, I'll inquire and then tell you, and then message. And षष्ठी विभक्ति तृतीया विभक्तियोः भेदं do with some more writings you can present. Kartik Mahoday, two and into, that also please do. Two, suppose going to school and entering into the Vidyalaya, that also is very much. सप्तमी प्रति द्वितीया विभक्ति. There also I am we must making do mistakes. that comparative. Then विद्यालये अस्मि, अहं विद्यालयं गमिष्यामि. There I am making mistakes. When I should use Ditiya, when I should use other thing, I am making mistake. Two and into. आसन्दे तिष्ठामि, अहम् आसन्दं स्वीकरोमि. अथवा that sort of a difference. अस्तु, तदपि next class. Yes. We learned Vartamana Kalam and Bhavishyat Kalam. Bhuta Kalam we did not learn. But incidentally, when we write some stories and all, it is all past. That's why you should write your own stories. Past I am not able to write in Sanskrit. मुरलीधर महोदय, एक कार्यं करोतु. सर्वान् भूतकालस्य कथां भविष्यकालात् करो, भविष्यकाले लिखतु, परिवर्तनं करोतु. अस्तु, समापयामः वा? ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः. धन्यवाद महोदय. धन्यवाद.